अस्तु मित्र आगच्छ अस्मिन् कटे निषीद। अत्र वाक्येषु पदानि सुलभानि सन्ति प्रायेण यत्र कश्चित् प्रष्टुमिच्छति पदस्य अर्थस्य विषये अथवा किमपि तस्य रूपस्य विषयेपि कृपया पृच्छतु अन्यथा अग्रे सरेम सुलभमेव अस्ति। मित्र तत्र सम्भाषणमिति कृत्वा यत्र प्रश्नाः सन्ति तथा प्रश्नरूपेण प्रश्नभावः आगच्छेत् पठनसमये। गोविन्दः शङ्कर किं तवाग्रजः गृहे वर्तते? नहीं स इदानीमापनं गतः। अपि वक्तव्यमस्ति किञ्चित्? अत्र द्वितीयं वाक्यं गोविन्दः शङ्कर किं तवाग्रजः गृहे वर्तते। अत्र महोदय सुरेशमहोदय किञ्चित् तस्य तवाग्रजः इत्युक्ते किम् इति किञ्चित् विवरणं करोतु। तव अग्रजः इत्युक्ते शङ्करस्य अग्रजः। अग्रजः इत्युक्ते एल्डर् ब्रदर्। यः अग्रे जातः सः अग्रजः। अग्रे पूर्वं जातः सः अग्रजः। अस्मिन् कटे निषीद अत्र अर्थः कः महोदय? जय महोदय कटे निषीद न जानामि। तव प्रष्टव्यम् अग्रे किमर्थं कटे इत्युक्ते किं? कटे कटः कटः पटः इत्यत्र कटः वसुमतिः नास्ति प्रायः। अन्या सौम्या भगिनी। Is it a bench, Mahoday? It's a mat. Okay. अनन्तरं निषीद निषीद निषीदति उपविश निषीदति उपविशति इत्यर्थः। अस्मिन् कटे उपविश। किं तवाग्रजः गृहे वर्तते? अस्ति किं तव सहोदरः गृहे इति प्रश्नः। शङ्करः जय महोदय नहीं no he has gone to the store. तस्य अत्र किम् कः अर्थः कः इति इदानीम् आपणं गतः। अपि वक्तव्यम् अस्ति किञ्चित् इति प्रश्नः। अस्य अर्थः कः? अपि वक्तव्यमस्ति किञ्चित्? वक्तव्यमस्ति। वक्तव्यम् अस्ति। वक्तव्यम् इत्युक्ते किम्? साहाय्यम् अन्यः कोऽपि? वक्तव्यम् अस्य अर्थः कः? You wish to speak, Mahoday? Speech. वक्तव्यम् प्रत्ययः कः? सम्यक् भगिनि। तव्यत्। तव्यत्। तव्यत् प्रत्ययः कस्मिन् अर्थे आगच्छति?
So we have seen tavyat before, right? Yes, Mahoday. Gantavyam, prashtavyam, दातव्यम तथा कस्मिन् अर्थे Tavyat is like should be. Should be. So api vaktavyam asti kinchit. So it's a question. I don't know how this should. I don't understand how it is coming over there. वाक्यस्य अर्थः अवगतः किम्? Also vaktavyam asti kinchit. Api, suppose if you would replace that vaktavyam to gantavyam, so what would it mean? Api gantavyam asti kinchit? Api gantavyam asti kutrachit? Should you go anywhere? Yeah, or there is no you here, right? Okay. So here kinchit is there. Api kinchit vaktavyam asti. Is there something to be told to him? Yes, something to be told. Tatra karmani vaktavyam karmani iti agata. Kinchit vaktavyam asti. Is there something to be told? To be told is karmani, right? Passive. Mahoday. Okay. Agre Govindah. मम भ्रातृरेकं पुस्तकं तवाग्रजस्य निकटे वर्तते तत् पुस्तकं नेतुम् अहम् आगच्छामः So प्रथमं वाक्यं किमिति आदौ भवतु. मम भ्रातृरेकं किमस्ति एतत्? मम भ्रातुः एकं. भ्रातुः एकम् इत्युक्ते किं? भ्रातुः एकं पुस्तकं तव अग्रजस्य निकटे वर्तते. भ्रातुः एकं. भ्रातुः इत्युक्ते अर्थः भ्रातुः सिब्लिङ्ग् अस्ति, परन्तु विभक्तिसहितं किं भवति? अर्थः कीदृशः भवति? विभक्तिसहितं सहोदरः भ्राता भ्रातुः अस्य विभक्तिः का? षष्ठी विभक्ति. षष्ठी विभक्ति. तर्हि भ्रातुः इत्युक्ते सहोदरस्य. मम भ्रातुः एकं पुस्तकं तव अग्रजस्य निकटे वर्तते. अत्र किम् अस्ति? किम् अस्ति? सम्भाषणम्. एकः बालकः अस्ति, द्वितीयः बालकः अस्ति. अयं शङ्करः, अयं गोविन्दः. गोविन्दः किं करोति? अत्र शङ्करः वदति, शङ्करः गोविन्दः. इदानीं किं भवति? शङ्कर-गोविन्द मध्ये भाषणं. शङ्कर वदति, मित्र आगच्छ, अस्मिन् कटे निषीद. गोविन्दं वदति. गोविन्दः शङ्कर किं तादृश? गोविन्दः शङ्करस्य गृहम् आगच्छति. शङ्करः वदति, गृहम् आगच्छ, अन्तः आगच्छ, उपविश. गोविन्दः आगच्छति. अनन्तरं तवाग्रजः गृहे वर्तते. शङ्करः वदति, नहि, इदानीं सः आपणं गतः, अपि वक्तव्यमस्ति किञ्चित् इति. शङ्करस्य गृहमेतत्. गोविन्दः वदति, न, मम भ्रातुः एकं पुस्तकं तव सहोदरस्य निकटे वर्तते. इत्युक्ते प्रायः गोविन्दस्य भ्राता अग्रजः शङ्करस्य अग्रजः इति मित्रता अस्ति तयोर्मध्ये. शङ्करस्य भ्राता गोविन्दस्य भ्रातुः मित्रम्. ओके. भ्रातुः पुस्तकं तव निकटे वर्तते. तत् पुस्तकं नेतुम् अहम् आगच्छम्.
अस्य अर्थः ज्ञातः तत् पुस्तकं नेतुम् अहम् आगच्छम् इति कीदृशं रूपं सौम्या भगिनी? नेतुम् इस् तुम् प्रत्यय महोदय. अनन्तरम् आगच्छम्. Agacham is is it I could be I don't know. I think is it Anil Mहोदय? Oh, Agacham. Ta pratyay Mहोदय? No. Which one? Suresh Mahodaya, you were saying something. What is it? Agachama? Anybody remember? Anyone? Tat pustakam. Neetu. Huh? Is Smriti Bhagini back? Whom would we lose? We lost Smriti Bhagini. No, Agacham. Gam dhatuh lang lakaropānikāni vadantu. Gam lang ada bhu dhatu abhavat abhavat lang lakar bhutakal. Should you go back to the book? Abhavat abhavatam bhavan abhavah abhavatam abhavata abhavam. So okay, abhavav abhavam. So Idanim kim bhavati? yeah, so it's Agacham kim bhavati? Agacham is lang lakarah. Uttama purushah ekavachanam. Sorry Mहोदय, क्षम्यताम्. नास्तु अस्ति तत् कारणमेव एतत् अस्माकं मेलनं. तत् पुस्तकं नेतुम् अहम् आगच्छम् इत्युक्ते किम् अहम् आगतवान् अस्मि इदानीम् अथवा अहम् आगच्छम् इति भूतकाल प्रयोगः. शङ्करः तस्य पुस्तकस्य किं नामधेयम्? What is the name of the book? Of your book? नामधेयमिति नामैव. तस्य पुस्तकस्य किं नाम? गोविन्दः. रामायणं देवनागरी लिप्या मुद्रितम्. ओके. शङ्करः. अहो अस्ति. अहमेव दास्यामि. किं त्वं रामायणस्यर्थं बोधसि? So somebody can help how to split this, or you know this? Yeah. Ramayanasya artham. The meaning of Ramayana. Aho asti ahameva dasyami. So tasya bhrata tu nasti grihe. तर्हि पुस्तकं तु अस्ति, तो अहमेव दास्यामि पुस्तकं. किं पृच्छति शङ्करः? कं पृच्छति? गोविन्दं पृच्छति. किं पृच्छति? किं त्वं रामायणस्य अर्थं बोधसि? अस्य अर्थः कः? Do you understand the meaning? अस्य अर्थः कः? Anybody? संस्कृतेन. रामायणस्य अर्थं त्वं पाठितुम् इच्छति वा? पाठयितुम्. So there is already kim. There is no necessary of va again. Kim, remove that. Forget that va.
द क्वेश्चन किं त्वं रामायणस्य अर्थं बोधसि अर्थः कः पाठयितुं बोधसि अस्य अर्थः कः बट बोधयसि इति पाठयति but Jaya Mohdaya is saying understand but not teach. Not pathayasi. किं वदति अत्र बोधति बोधसि बोधनं करोसि so here अत्र बोधसि बोधति अस्य अर्थः जानासि इति किं त्वं रामायणस्य अर्थं जानासि तत्र पाठयति अर्थः भवति तदा बोधसि नास्ति बोधयसि बोधयति ओके निजन्तरूपं यथा पठति पाठयति अस्ति पाठयति तस्य निजन्तरूपं तथा बोधति बोधयति बोधति मीन्स स्वयं जानाति किं त्वं रामायणस्य अर्थं बोधसि मीन्स किं त्वं रामायणस्य अर्थं स्वयं जानासि इति अर्थः not teach teaching if it is teaching then it should be bodhayasi okay bagini everybody okay महोदय बोधसि बोधयसि तत्र जानासि एव किं त्वं रामायणस्य अर्थं जानासि अग्रे गोविन्दः गोविन्दः कुत्र sorry I was on mute and reading sorry nahi mamagrajo bodhati sah tatra atiyanam shlokan patati patitva tesham ardhan kathayati tesham mama okay so somebody can सन्धिच्छेदनं कृत्वा पठतु सम्यक् भगिनि मम अग्रजः बोधति बोधति जानाति इति सः इति सः तत्रत्यान् तत्रत्य इत्युक्ते तत्र स्थितान् तत्रत्यान् श्लोकान् पठति okay so anybody can you proceed fast तेषाम् अर्थान् कथयति so no problem here पठित्वा तेषाम् अर्थं कथयति सुलभम् अग्रे कः रामते what is tatratyan I didn't understand tatratya is like it's a visheshanam tatratya means tatra sthita iti so it could be any three tatratyaha janaha means people who are there okay tatra sthitaha janaha tatratyaha janaha okay tatratyah balakah okay धन्यवादः शङ्करः कः रामायणस्य कविः गोविन्दः वाल्मीकि महर्षिः शङ्करः तव गृहे के रामायणम् आकर्णयन्ति गोविन्दः मम माता पिता अग्रजा अहं मम अनुजा च सो अत्र शङ्करः तव गृहे के रामायणम् आकर्णयन्ति सो आकर्णयन्ति पदं निजन्तरूपं न आकर्णयन्ति मीन्स् टु लिसन् शृण्वन्ति
तव गृहे के के रामायणं मम तु अत्र सन्ति मम माता पिता अग्रजा अहं मम अनुजः च अनुजश्च इत्युक्ते गोविन्दस्य गृहे कति जनाः सन्ति 6 गोविन्द गोविन्दस्य अग्रजा अपि अस्ति प्रीवियस्लि इट् वास् एड् अग्रजस्य पुस्तकं 7 जनाः ओके शङ्करः भवतु प्रकोष्ठे पेटिकायां तत् पुस्तकं विद्यते आनीय यच्छति सो किम् अभवत् इदानीं तस्य प्रकोष्ठे पेटिका अन्ते तत् पुस्तकं विद्यते आनीय यच्छामि इति सः उक्तवान् सो अत्र पदं प्रयुक्तमस्ति अन्ते इति पेटिकायाः अन्ते इति उक्तम् भवत्या व्हाट इज द डिफरेंस बिटवीन अन्ते और अन्तः पेटिकायाम् अन्तः तस्य भेदः कः अत्र अन्तः अन्ते व्हाट इज द डिफरेंस अन्ते इति सप्तमी विभक्ति ante is ending antah is inside ante महोदय ante like that at the end antah is inside यच्छामि यच्छति गोविन्दः इदानीम् अहं गमिष्यामि तव रात्रि पुस्तकस्य वृत्तं निवेदय इदानीम् अहं गमिष्यामि तव भ्रात्रे पुस्तकस्य वृत्तं निवेदय भ्रात्रे अर्थः सहोदर इति शब्दः भवति चेत् भ्रात्रे अस्य विभक्तिरूपं किं भवति सहोदरस्य रूपं सहोदरपदस्य रूपं सहोदराय तव सहोदराय पुस्तकस्य वृत्तं निवेदय वृत्तम् इत्युक्ते कथा वार्ता निवेदय अस्य अर्थः वदतु इति वदतु इदानीम् अहं गमिष्यामि तव भ्रातृ अस्तु अग्रे शङ्करः तिष्ठ तावत् इदं क्षीरं पिब तिष्ठ तावत् अस्य अर्थः तिष्ठ इत्युक्ते किम् wait महोदय wait there wait a little wait a bit तिष्ठ तावत् इदं क्षीरं पिब drink some milk अस्तु एवम् एवं means ओके अस्तु पिबति क्षीरं पिबति शङ्करः अहमपि रामायणं श्रोतुमिच्छामि तर्हि प्रतिदिनं सायमागच्छ अतीव मधुरं रामायणम् इदं महाकाव्यमिति पण्डिताः कथयन्ति शङ्करः इतः परं प्रतिसायमागमिष्यामि महान् सन्तोषः अहं गच्छामि नमस्ते अत्र शङ्करः इतः परम् इति उक्तं सम्यक् एव परन्तु जनरली सामान्यतः तस्य इतः परं like it has to be said like that itah param it's after now onwards itah param
प्रतिसायम् आगमिष्यामि. ओके. गोविन्दः महान् सन्तोषः. अहं गच्छामि. नमस्ते. ओके. अन्ते किमस्ति? अस्तु. कूजन्तं राम रमेति कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलम्. अस्तु. तत्पूर्वम् अस्मिन् in this sambhashanam, so words have to be noted. One thing, also the way the sambhashanam is written, the words which are used, like a bhutakala, prashna with the kim, and some simple combinations of sandhis which are to be noted. Okay, subhashanam. कूजन्तं राम रामेति मधुरं श्लोक इति सुभाषितम्. कस्य नमनं भवति अत्र? नमनं कस्य? रामस्य. अस्तु. सुभाषणस्य सन्धिच्छेदनं सम्यक् भगिनि. कूजन्तं रामः इति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकि कोकिलम्. अन्वयः कूजन्तं महोदय वन्दे अहं वन्दे. So first you have to get the kriyapadam. Okay. So is there any other kriyapadam that also you can look? So it doesn't look like. So vande, aham vande, kriyapadam siddhameva. Aham vande iti. Aham iti kartrupadam. Kam vande. Vande kim karomi? Vande. Vandanam karomi. Kam vande. कम वंदे देवं वंदे कम वंदे वाल्मीकि कोकिलं वन्दे. सो कम इति क्रियापदं कर्मपदम् अपेक्षितं. कर्मपदं द्वितीयविभक्ति कम इति वाल्मीकि कोकिलम् इत्यस्ति. वाल्मीकि कोकिलं वन्दे. करेक्ट्. तत्र वाल्मीकेः नमनम् अत्र. इट्स् वाल्मीकि नमनं, नाट् रामनमनं. वाल्मीकि नमनं. वाल्मीकि कोकिलं. वाल्मीकि कोकिलम् इति कस्य नमनं? कम वन्दे? वाल्मीकि कोकिलं. वस्तुतः कोकिलमेव. वाल्मीकि इव वाल्मीकि एव कोकिलम्. अथवा वाल्मीकि नाम कोकिलम्. कोकिल इत्युक्ते पिकः. पिकः किं करोति? किमर्थं प्रसिद्धः पिकः? कूजन्ति. कदा शाखाम्. ओके. कदा सामान्यतः पिकः इति पक्षी कीदृशः वाल्मीकि कोकिलं? कूजन्तं वाल्मीकि कोकिलं. अस्तु. परन्तु पिकः कदा कस्मिन् समये कूजति? सामान्यतः पिकः इति पक्षी भवति ककु प्रातःकाले. प्रातःकाले अथवा वसन्तसमये कूजति इति प्रसिद्धः. तर्हि कोकिलं वाल्मीकि इति कोकिलः तं वन्दे. सः किं करोति? कीदृशं? कूजन्तं. कूजन्तम् इति द्वितीया विभक्ति. कूजन्तं वाल्मीकि कोकिलं वन्दे. इदानीं पुनः किं करोति वाल्मीकि कोकिलः? किं कूजन्तम् इति प्रश्नः. पुनः कूजन्तं वाल्मीकि कोकिलं किं कूजन्तं? मधुराक्षरम्. मधुराक्षरं. पुनः मधुरम् अपि अस्ति मधुराक्षरम् अपि अस्ति. अक्षरमेव मधुरं मधुराक्षरं तदपि तस्य कोकिल कूजनमपि मधुरमेव. किं कृत्वा कूजति? आरुह्य कविताशाखाम्.
आरुह्य कूजति आरुह्य किम् आरुह्य कविताशाखाम् आरुह्य कविता इति शाखा कविता इति शाखा वृक्षस्य शाखा कस्य वृक्षस्य शाखा इति न उक्तम् अत्र परन्तु चिन्तनं करोतु कस्य वृक्षस्य शाखा भवति कविता प्रश्नः भवति अत्र आरुह्य कविता शाखां कस्य वृक्षस्य शाखा भवेत् रामायणम् रामायणम् इत्येव कविता कविता शाखा कस्य वृक्षस्य साहित्यस्य अथवा इतिहासस्य शाखा इति अस्ति कविता पद्यस्य शाखा कविता शाखा अनन्तरं किं मधुरं मधुराक्षरं किम् अस्ति अक्षरं अत्र मधुरम् अक्षरं राम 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 द्विवारं सम्बोधनम् अस्ति राम राम इति पूजते It's beautiful. इति कुत्र भवति एतत् आसीत् अस्माकं पूर्वं रामरक्षास्तोत्रे अस्ति अस्तु विरमामः अद्य धन्यवादः महोदय धन्यवादः नमस्कारः धन्यवादः